हरिः ॐ। ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपात सभूमिगुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलं। ॐ हिरण्यवर्णं हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। ॐ पुरुष एवेदग्ं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्नेनातिरोहति। ॐ तम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं निन्देयमगामश्वं पुरुषानहम्। ॐ एतावानस्य महिमातो जायाश्च पूरुषः पादुश्च विश्वा भूतानि त्रिपादस्यामृतं देवी। ॐ अश्वपूर्वामृतमदीयां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषताम्। ॐ त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येहा भवत् पुनः ततो भिक्मं व्यक्रामत्साशनानशने अभि। ॐ कंसोऽस्मितां हिरण्यप्राकारम् आर्द्रां ज्वलन्तीं तृप्तं दर्पयन्तीं पद्मे स्थितां पद्मवर्णं तामिहोपहवये श्रियम्। ॐ ततो वीरारजायत विराजो अधिपूरुषः स जातो अत्यरित्यत पश्चात् भूमिमथो पुरः। ॐ चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तं पद्मिनीमिं शरणमहं प्रपद्ये अलक्ष्मीमे नश्यतां त्वां वृणे। ॐ तस्माद्यज्ञात् सर्वभूतः सम्भ्रतं प्रखदाजम्म पशूंस्तांश्चक्रे वायव्यां नारण्याग्राम्यश्च जे। ॐ आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायन्तरायश्च बाह्य अलक्ष्मीः। ॐ तस्माद्यज्ञात् सर्वभूतऋचः सामानि जग्निरे छन्दाग्मुसि जग्निरे तस्माद्यजु तस्माद्यजायत। ॐ उपैतु मम देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। ॐ तस्मादश्वा अजायन्त जे केचोभयादतः गावो ह जग्निरे तस्मात् तस्माज्जाता अजावयः। ॐ क्षित्पिपासमलं ज्येष्ठम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वं निर्णुद मे गृहद। ॐ तं जग्नं बर्हिः किप्रोक्षं पुरुषं जातमग्रतः तेन देवा अयजन्त सद्या गृहयश्च जे। ॐ गन्धद्वारं दुराधर्षं नित्यपुष्टं करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियम्। ॐ तत्पुरुषं यददुः कतिधा व्यकल्पयन् मुखं किमस्यात्सीत् किं बाहु किमु रूपादा उच्यते। ॐ मनसः काममाकूतिं वाचः सत्यमशीमहि। ॐ मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रेश्रयतं यशः। ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैषः पद्भ्यागुशूद्रो अजायत। ॐ कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पदममालिनीम्। ॐ चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखात् अग्निरजायत। ॐ आपः सृजन्तु स्निग्धानि चिकलितवसमे गृहे नीचदेवीं मातरं श्रियं वासय मे कुले। ॐ नाभ्या आसीदन्तरिक्षगुंशीरश्नद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन्। ॐ आर्द्रं यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह। ॐ यत्पुरुषेण हविखा देवा जग्नमतन्वद वसन्तोऽस्यासीदा जङ्घिक्म इद्मः शरद्धविः। ॐ आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। ॐ सप्तास्यासन् परिदयस्त्रिः सप्तसमिधः कृताः देवा जग्नं तन्वाना अबध्नन् पुरुषं पशुम्। ॐ तम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतम गावो दास्युष्वान् विन्देयं पुरुषानहम्। ॐ यज्ञेन यज्ञमयजं तदेवास्तानि धर्माणि प्रथमानि आसन् तेहनाकं महिमानः सचं दयत्र पूर्वे सद्याः सन्ति देवाः। ॐ यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीलक्ष्मीनारायणार्पणम् अस्तु। श्रीलक्ष्मीनारायण भगवान् की जय।